बंधूंनो भगिनींनो आणि मित्रांनो मी रवींद्र चौधरी आपणा सर्वांना नमस्कार करीत आहे आज आपण श्री दुर्गा सप्तशतीमधील दहाव्या अध्यायाचे पठण करणार आहोत हरी ओम अथ श्री दुर्गा ओम नमशंडिका य अथ दशमोध्याया अथ ध्यानम् ॐ उत्तप्त हेमरुचिरां रविचन्द्रवह्निनेत्रां धनुशरयिताङ्कुशपाशूलं रम्यैभुजश्च ददतिं। शिवशक्तिरूपां कामेश्वरीं हृदि भजामि धृतेन्दुलेखाम् ॐ नमः शण्डिकायी ॐ ऋषिरुवाच निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसम्मितम् हन्यमालम् बलं चैव शुम्भः क्रुद्धो ब्रविद्वचः बलावले पादुष्टे त्वं मा दुर्गे गर्वमावह अन्यासां बलमाश्रित्य युध्यसे यातिमानि दिव्योवाच एकैवाहं जगत्यत्र द्वितीया काममापरा दुष्टमय्येव विशन्त्यो मद्विभूतयः ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयम् तस्यादेवस्तनो जग्मुरेकेवासीत्तदाम्बिका देव्योवाच अहम् विभूत्या बहुभिररूपैर्यदास्थिता तत्संवृतं मय्यैकैव तिष्ठा म्यज्जु स्थिरो भव ऋषिर्वाच ततः प्रवकृते युद्धं देव्या शुम्भस्य चोभयोः पश्यैतां सर्वदेवानां च दारुणम् शरवर्षैषितैश्रैस्तथास्त्रैश्चैव दारुणैः तयोर्योद्धुमभूद्भय सर्वलोकभयङ्करम् दिव्याणास्त्राणि शतषु मूचे यान्यताम्बिका भुञ्जतानि दैत्येन्द्रस्तत्प्रतिघातकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी बभुञ्जलीलयैवोग्र हुङ्कारोच्चारणादिभिः ततः शरशतैर्देवीमाच्छादयत सोऽसुरः सा पि तत् पिता देवी धनुश्चिच्छेदचेशुभिः छिन्नेऽपि धनुषि दैत्येन्द्र तथा शक्तिमथा ददे चिच्छेददेविचक्रेण तामप्यस्य स्थिता ततः खड्गम उपादाय शतचन्द्रं च भानुमव्यधावत्तदा देवीं दैत्यानामधितेश्वरः तस्याप्रतत एवाशु खड्गं चिच्छेदचण्डिका धनुर्मुक्तैर्षितैर्बाणैः शर्मचार्करामलं हताशु स तदा दैत्यश्चिन्नधन्वा विसारथी जग्राहमुद्गरं घोरमम्बिका निधनोध्यतः चिच्छेदापतस्तस्य मुद्गरं, मुद्गरं निशितैः शरैः तथापि सोभ्यधावत्तां मुष्टिमुद्यम्य वेगवान् समुष्टिं पातयामास हृदये दैत्यपुङ्गवः देव्यास्तं चापि सा देवी तलेनो रस्य ताडयत् तलप्रहाराभिहतो महीतले, स दैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्त्य च प्रगृह्योर्चैदेवीं गगनमास्थितः तत्रापि सा निराधारा युविधे तेन चण्डिका नियुद्धम् खे चण्डिका च परस्परं चक्रतु प्रथमम् सिद्धमुनिविस्मयकार्कम् ततो नियुद्धं सुचिरं कृत्वा तेनाम् विकासः उत्पात्य भ्रामयामास चिक्षेपधरणीतले स क्षिप्तो धरणिम् मुष्टिमुद्यम्य वेगिताः अभ्यधावत्तुष्टात्मा चण्डिकादिधनेच्छयां तमायान्तं ततो देवी सर्वदैत्यजनेश्वरं जगत्याम् पातयामास भीत्वा शूलेन वक्षसि स गतासु पपातुर्व्यां देवी शूलाग्रवीक्षतः चालयन् सकलं पृथ्वीं साब्ध्विदीपां सपर्वतां ततः प्रसन्नम् अखिलं हते तस्मिन् दुरात्मनि जगत्स्वास्थ्यमतिवाप निर्मलं चाभवन्नवः उत्पातमेघाः सोल्का ये प्रागा संस्थे शमं ययुः सरितो मार्गवाहिन्यस्तथा संस्तत्र पातिते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभुर्वनिहते तस्मिन् गन्धर्वा ललितं जगुः अवादयन्स्तथैवान्ये न नृतश्चापसरोगणाः पुण्यास्तथा वाताः सुप्रभो बुद्धिवाकरः जज्वलुश्शागनयः शान्ता शान्तादिग्जनितस्वनाः ॐ इति श्रीमार्कण्डीयपुराणे सावर्णिके मन्वन्तरे देवी महात्मे शुंभवधू दशमोध्या झालेली सेवा मी दुर्गा मातेचे चरणी समर्पण करीत आहे हे देवी दुर्गामाते श्री दुर्गा, दुर्गा सप्तशतीचे पठण करताना माझे काही उच्चार चुकले असल्यास मला क्षमा कर क्षमस्वापराधम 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 मी रवींद्र चौधरी आपल्या सर्वांना नम्र विनंती करतो की आपण माझ्या चॅनलला लाईक करा शेअर करा कमेंट करा आणि सबस्क्राईब करून से बटन दाबा धन्यवाद धन्यवाद धन्यवाद